Pangki kereta mabut biaya. Thank you.
ಮದ್ವಿರದ ಪಂಚಾಸ್ಯ ರಮಣೀಯಕ ಮಂದಿರಂ ಸೋಮೋಪಮಾನನಂ ಶ್ರೀಮದ್ ರಾಮಚಂದ್ರ ಗುರುಂ ಭಜೇ ಪದಂ ಸದಾ ತಂ ಸರ್ವಭೂತಾಭಯದಂ ವಿಭವೈರನ್ವಿತಂ ಪರಂ ನಾರಸಿಂಹಂ ಗುರುಂ ಚಾಪಿ ನವಂ ಜ್ಞಾನಾರ್ಣವಂ ಭಜೇ ಸತ್ಯಸ್ವರೂಪಂ ಸಜ್ಞಾನನಿಷ್ಠಂ ಸಾಕ್ಷಾತ್ ಶಿವಂ ಪರಂ ಸದಾ ದಾನರತಂ ದಾನ ಯಾಸ್ತು ನಮೋ ನಿಶಂ ಭವ್ಯಾತ್ಮ ಜ್ಞಾನ ನಿರ್ಭೂತ ವಿದ್ಯಾ ಕಾರ್ಯೋಪಲಬ್ಧಯೇ ಮಾರಮಾತಂಗ ಪಂಚಾಸ್ಯಂ ಮದ ಸರ್ಪ ದ್ವಿಜರ್ಷಭಂ ನೃಸಿಂಹ ಭಾರತೀಂ ವಂದೇ ಚಿತಾಕ್ಷ ತುರಗಂ ಸದಾ ಚಂದ್ರಮಸಂ ವಂದೇ ಸಚ್ಚಿದಾನಂದಯೋಗಿನಂ ಅಭಿನವ ಪದ ಪೂರ್ವಾನ್ ಸಚ್ಚಿದಾನಂದ ಸಂಜ್ಞಾನ್ ನಿಗಮ ಶಿಖರ ವೇದ್ಯಾನ್ ನಿತ್ಯ ಕಲ್ಯಾಣ ರೂಪಾನ್ ತ್ರಿಭುವನ ಜನ ವಂದ್ಯಾನ್ ಸರ್ವಲೋಕೈಕ ಹೃದ್ಯಾನ್ ಹೃದಯ ಕಮಲ ಮಧ್ಯೆ ಭಾವಯಾಮ್ಯಂಬುಜಾಸ್ಯಾನ್ ಪ್ರಹ್ಲಾದ ವರದೋ ದೇವೋ ಯೋ ನೃಸಿಂಹ ಪರೋ ಹರಿಃ ನೃಸಿಂಹೋಪಾಸಕಂ ನಿತ್ಯಂ ತನ್ ನೃಸಿಂಹ ಗುರುಂ ಭಜೇ ಶ್ರೀ ಸಚ್ಚಿದಾನಂದ ಶಿವಾಭಿನವ್ಯ ಭಾರತ್ಯಭಿಧಾನ್ಯತೀಂದ್ರಾನ್ ವಿದ್ಯಾನಿಧೀನ್ ಮಂತ್ರನಿಧೀನ್ ಸದಾತ್ಮನಿಷ್ಠಾನ್ ಭಜೇ ಮಾನವ ಶಂಭುರೂಪಾನ್ ಸದಾತ್ಮಧ್ಯಾನ ನಿರತಂ ವಿಷಯೇಭ್ಯಃ ಪರಾಮುಖಂ ನೌಮಿ ಶಾಸ್ತ್ರೇಷು ನಿಷ್ಣಾತಂ ಚಂದ್ರಶೇಖರ ಭಾರತೀಂ ವಿವೇಕಿನಂ ಮಹಾಪ್ರಜ್ಞಂ ಧೈರ್ಯೌದಾರ್ಯ ಕ್ಷಮಾನಿಧಿಂ ಸದಾಭಿನವ ಪೂರ್ವಂತಂ ವಿದ್ಯಾತೀರ್ಥ ಗುರುಂ ಭಜೇ ಭಾರತೀ ಕರುಣಾಪಾತ್ರಂ ಭಾರತೀ ಪದಭೂಷಣಂ ಭಾರತೀ ಪದಮಾರೂಢಂ ಭಾರತೀ ತೀರ್ಥ
अभयवरदो नैव तगणः त्वमे
विनया भयाक्रातुं दातुं फलमपि च वाञ्छा समधिकम् शरण्ये रोगानां तव हि चरणावेव निपुणम् हरिस्त्वा माराध्य प्रणत जन सौभाग्य जननी पुराणानि भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोपित्वा नत्वा प्रतिनयललेखेन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महदा धनुः पौष्पौ मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायोधनरथः तथाप्येकः सर्वम् हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगदिदमनन्दो विजयते वणत्काञ्चीदामा करिकलभगुम्भस्तनदधा परीक्षीणा मध्ये परिणत शरच्चन्द्रवदना धनुर्बाणान् पाशम् शृणिमपि दधानाकरतलैः पुरस्तादास्तां नः पुरमधिपुराहो पुरुषिणः सुधासिन्धोर्मध्ये सुरविदपि वाटी परिवृते मणिद्वीपे नीपोपवनमति चिन्तामणिगृहे शिवागारे मञ्चे परमशिवपर्यङ्कनिलया भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरे महीं मूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोपिभ्रूमध्ये सकलमपि भित्त्वा कुलपथम् सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमध्युष्टवलयम् स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रत्रिवलयत्रिरेखाभिः सार्धम् तव शरणकोणाः परिणताः त्वदीयं सौन्दर्यं सुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौत्सुक्यात् अमरललना यान्ति मनसा तपोभिर्दुष्प्रापाम् अपि गिरिशसायुज्य पदवी नरं वर्षीयांसं नयनविरसं नर्म सुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणी बन्धाः कुचकलशविश्वस्तसिचयाः हठात्कृत्यत्काञ्च्यो विगलितदुपूरा युवतयः क्षितौ षत् पञ्चाशत् द्विसमधिकपञ्चाशदुदके कुताशे द्वाषष्टिः चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशत् मनसि च चतुष्षष्टिरिदिये मलूखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्जोत्स्ना शुद्धा शशियुतचटाचूटमकुटा वरत्रा सद्राणस्फटिकघटिका पुस्तककरा
सुतां सन्निदधते मधुक्षीरद्राक्षा मधुरि मधुरीणां कणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिम् भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्चि प्रेयस्याः तरुणतर शृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी सवित्रीभिर्वाचा शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सह जननी सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वा देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामुर्वीम् अरुणिमणिमग्नां स्मरति यः भवन्त्यस्यत्रस्य त्वनहरिणशालीननयनाः सहो वश्यावश्याः करिगतिनगीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथगदा ससद्यः संक्षोभम् नयति वनिता इत्यति लघु त्रिलोकीमप्याशुभ्रमयति रवीन्दुस्तनयुगा किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदित्वा माधत्ते हिमकरशिलामूर्तिनिवयः ससर्पाणां दर्पम् शमयति शकुन्ताधिव इव चरप्लुष्टां दृष्ट्या सुखयति सुधाधारशिरया तटिल्लेखा तन्वीं तपनशशिवैश्वानरमयीं षण्णां षण्णामप्युपरि कमलानां तव कला महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तो दधति परमाह्लादलहरे भवानि त्वं दासे मयि वितर दृष्टिं सकरुणां निस्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निज सायुज्य पदवी ब्रह्मेन्द्रस्फुटमकुटनीराजितपदा त्वया कृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्थं शम्भो अपरमपि शङ्के हृदमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनम् भ्यामानन्दम् उदिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवतिरुद्रः क्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वम् तदिदमनुगृह्णाति च शिवः तवाम्यामालम्ब्यक्षणचलितयोर्भ्रूलतिकयो त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वत् मुकुलितकरोत्तं समकुटाः विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं विनाशो भजति धनुरो याति निधनम्
चन्द्री महेन्द्री विरतिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपोजल्पशिल्पम् सकलमपि मुद्राविरचना गतिः प्रादक्षिण्यक्रमणमशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायः तव भवतु यन्मे विलसिताः सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणी विपद्यन्ते विश्वे विधिशतमखाद्यादिविशदः करालं यक्ष्वेलं कवलितवतः कालकलना नशम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैलिञ्चं परिहर पुरः कैटभभिदः कठोरे कोटीरे स्खलसि च निजं भारि वपुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोऽपिर्विजयते स्वदेहोद्भूताभिः घृणिघिरणिमाद्याभिरभितो निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यम् तस्य त्रिनयनसमृद्धिम् प्रणयतो महासंवर्ताग्निः विरचयति नीराजनविधिः चतुष्षष्ट्यार्तन्त्रैः सकलमभिसन्धाय भुवनम् सिद्धिप्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धात् अखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रम् क्षितिकलमवातीतगदितम् शिवः शक्तिः कामः क्षितिरथरविशीतकिरणः स्मरोऽहं स शक्रः तदनु च परामारहायः अमीरुल्लेखाभिः तिसृभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवता स्मरं योनिं लक्ष्मी त्रितयमिदमातौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिका भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिकृतधाराहुतिशतैः शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगम् तवात्मानं मन्ये परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुगतिभावेन विदुषे कर्वाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराधं भक्त्या रविशशिशुचीनाम विषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकम् शिवं सेवे देवी अविशिवसमानव्यवसे
चैतरसिकम् भजेऽहं सर्वं किमपि महता मानसचरम् यदा लापादष्टादशगुणित विद्या परिणतिः यदा दत्ते दोषाय गुणमखिलमद्युत्पय स्वन्तं शक्त्या तिमिरपरिपन्थस्फुरणया स्फुरन्नानारत्नाभरणमालेन्द्रतंसं तव श्यामं मेघं कमपि मणिपूरैकशरणम् सेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम् तवाधारे मूले समययानास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्याम् उदयविधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनक जननी मज्जगदे गतैर्माणिक्यत्वं गगनमणिभिः साम्रघटितम् किरीटं ते हैवम् किमभिरसिते कीर्तयति सनीरे यच्छायाच्छुरणशबलं चन्द्रशकलं धनुशौनासीरम् त्वमिति नैवद्भाति शिषणा तदैतेन्दीवरवनम् धनस्निग्धश्लक्ष्मम् यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये बलमथनपाटी विटपिना तनोतु क्षेमन्नः तव वदन सौन्दर्यलहरी परीवाहस्योतः सरणि सीमन्तसरणि वहन्ती सिन्दूरं प्रबलकवरी भारतिमिरद्विषां वृन्दैर्वन्दीकृतविवनवीनाकिरणम् अराली स्वाभाव्यात् हरिकलभसक्तिभिरलकैः परीतन्ते वक्त्रम् दशनरुचि किञ्चल्करुचिरे सुगन्धौ माटन्विस्मरदनचक्षुर्मधुरितः ललाटं लावण्यद्युतिविमलमाभादितमयति द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलम् विपर्यासन्न्यासात् मुहयमपि सम्भूय च मिथः भुवने किञ्चित् भुवनभयभङ्गव्यसनिनि मदीये नेत्राभ्यां कृतगुणम् धनुर्मन्ये सौख्ये दरकरगृहीतं गतिपते ोष्ठे मुष्टौ च स्फुरन्तरः सूते सव्यं तव नयनमर्कात्मकतया या मां वामन्ते सृजति जनीनायकतया तृतीया ते दृष्टिः दरदलित हेमाम्बुजरुचिः समाधत्ते विशालाः
कमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गात् अलिकनयनम् किञ्चिदरुणम् छदपुटकवाटम् कुवलयम् सहादि प्रत्यूषे निशित विघटय्य प्रविशति दृशाद्राही यस्य नरदहितनीलोत्पल रुचा रवीयाम् सन्दीनम् स्नपय कृपया मामपि शिवे अनेनायम् धन्यो भवति न च देहानि शर्वाणि श्रवणचूकाभ्याम विरलम् चमत्कार श्लाघा चलित शिरस कुण्डल गणो चमत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते
असौना सा वंशः सुहिनगिरिवंशध्वजपटे त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् स्वहत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितम् समृद्धा यत्तासाम् बहिरपि च मुक्ता मणिधरः प्रकृत्या रक्तायाः तव सुदतिदं तच्छदरुचेः प्रवक्ष्ये सादृश्यम् जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्बप्रतिफलनरागादरुणितम् मध्यारोढुम् कथमिव विलज्जेत कलया स्मितज्योत्स्ना जालम् तव वदन चन्द्रस्य पिबताम् चकोराणामासीत् अतिरसतया चञ्चुजडिमा अतस्ते शीतांशोः अमृतलहरीमाम्लरुचयः पिबन्ति स्वच्छन्दम् निशि निशि भृशम् काञ्जिकधिया अविश्रान्तम् पत्युः गुणगणकथाम्रेडन जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनायाः स्फटिकदृशदच्छच्छ विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यबहुधा प्रणे चित्वा दैत्यान् अपहृतशिरस्त्रैः कवचिभिः निवृत्तैश्चण्डांश त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशद कर्पूरशकला विनीयन्ते मातः तव वदन ताम्बूलकबलाः विपञ्चालायन्ति विविधमपदानम् पशुपतेः त्वयारब्धे वक्तुम् चरितशिरसा साधुवचने तदीयैर्माधुर्यैः अवलपिततन्त्री कलरवाम् निजाम् वीणाम् वाणी निचुलयति चोलेन निभृतम् कराग्रेण स्पृष्टम् तुहिनगिरिणा वत्सलतया गिरीशेनोदस्तम् मृगुरधरपालाकुलतया करग्राह्यम् शम्भोः मुखमुकुरवृन्तम् गिरिसुते कथङ्कारम् ब्रूमः तव चुबुकमौपम् व्यरहितम् भुजाश्लेषा नित्यम् पुरदमयितुः कण्टकवती तव ग्रीवा धत्ते मुखकमलनालश्रियमियम् स्वतश्वेता काला गरुबहुलजम्बालमलिना मृणालीला नित्यम् वहति यदोहारलतिकाये गले रेखा तिस्रो गदिगमकगीतैक निपुणे विवाहव्यानन्दप्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुररागाकरभुवा त्रयाणाम् ग्रामाणाम् स्थितिनियमसीमान इवले मृणाली मृत्वीनाम् तव भुजलतानाम् चतसृणाम् चतुर्भिः सौन्दर्यम् सरसिज भवस्तौति वदनैः नखेभ्यः सन्त्रस्यन् प्रथममथनादन्धकरिपोः चतुर्णाम् शीर्षाणाम् सममभयहस्तार्पणधिया नखानामुद्योतैः नवनलिनरागम् विहसताम्
karanante kantim kathaya kathaya mah kathamume kaya chitva samyam bhajatu kalaya hanta kamalam yadi kridal lakshmi charana tala laksha rasa chanam samande viskanda vipavadana pitam stana yugam tamedam nah khedam haratu sadatam prasnutam yada lokya shanka pulita hrudayo hasa janakah स्वकुम्भौ हेरम्बः परिहृषति हस्तेन झटिते अमूते वक्षोजौ अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो न गपतिपताके मनसिनः पिबन्तौ तौ यस्मात् अविदितवधूसङ्गरसिकौ मारावद्यापि विरदवदन क्रौञ्चदलनम् वहत्यम्बस्तम्बेरमदनुजकुम्भ प्रकृतिभिः समारब्धा मुक्ता मणिभिरमला भारलतिका कुचा भोगो बिम्बाधर रुचिभिरन्तश्च बलिता तदापव्या विश्राम् पुरदमयि दुःखीर्तिविवते तव स्तन्यम् मन्ये धरणिधर कन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तम् द्रविडशिशुरास्वाद्य तव यत् कवीनाम् प्रौढानाम् अजनिकमनीयः कवयिता हरक्रोधज्वाला बलिभिरवलीढेन वपुषा गभीरे तेनाभिसरसिकृतसङ्को मनसि जः समुत्तस्थौ तस्मात् अजलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिते यदे तत्कालिन्दी तनुतरतरङ्गाकृति शिवे कृशे मध्ये किञ्चित् जलितव यद्भाति सुधिया विमर्दादन्योन्यम् कुचकलशयोरन्तरगतम् तमोभूतम् व्योम प्रविशदिव नाभिम् कुहरिणी स्थिरो गङ्गावर्तः स्तनमुकुलरोमावलिलता कलावालम् भूतम् रतेर्लीलागारम् किमपि तव नाभिर्गिरिसुते पुनर्द्वारम् सिद्धेः गिरिशनयनानाम् विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन् तिलकशनकैस्तृत्यत इव चिरन्ते मध्यस्य त्रुटिततटिनीतीरतरुणा समावस्थास्तेनो भवतु कुशलं शैलतनये कुचौ सद्यस्मित्यत्तटघटितकूर्पासभिदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयत तव द्रातुम् भङ्गात् अलमिति वलग्रम् तनुभुवा त्रिधानद्धम् देवि त्रिवलिलवलीवल्लिभिरिव गुरुत्वम् विस्तारम् क्षितिधरपतिः पार्वति निजादार्जित्य त्वयि हरणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषाम् वसुमतीम् नितम्ब प्राग्भारः स्थगयति रघुत्वम् नयति च
करीन्द्राणां शुण्डां कनककदलीकाण्डपटलीं भाभ्याम् ऊरुभ्याम् सुभयमपि निर्जित्य भवति सुभक्ताभ्यां पत्युः प्रणति कठिनाभ्यां गिरिसुते विघ्ने जानुभ्याम् विबुध करिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते विषङ्गौ जङ्घेदे विष्णुशिखो यदग्रे दृश्यन्ते दशशरफलाः पादयुगले नखाग्रच्छत्मानः सुरमुखशाणैकनिशिता श्रुतीनां मूर्धानो दधति तव यौ शेखरतया ममाप्येतौ मातः शिरसि दयया धेहि चरणौ ययोः पाद्यं पाथः पशुपतिजटाजूटतटिनी ययोर्लाक्षा लक्ष्मीः अरुणहरिचूडामणिरुचिः नमो वाकं ब्रूमा नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालग्नगमने असूयत्यत्यन्तम् यदपि हननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे स्पृशा कृत्वा गोत्रस्खलनमथ वै लक्ष्यनमितम् ललाटे भर्तारम् चरणकमले ताडयति ते चिरादन्तः शल्यम् दहनकृतमुन्मूलितवता तुलापोटिक्वाणैः किलिकिलितमीशानरिपुणा हिमानी हन्तव्यम् हिमगिरिनिवासैकचतुरौ निशायां निद्राणम् निशिचरमभागेश विशदौ वरं लक्ष्मीपात्रम् श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम् पदन्ते कीर्तीनां प्रपदमपदं देवि विपदा कथं नीतं सद्भिः कठिनकमठीकर्परतुरा कथं वा बाहुभ्याम् उपयमनकाले पुरभिदा यदादायत्यस्तम् दृशदिवयमानेन मनसा नखैर्नाकस्त्रीणाम् करकमलसङ्कोचशिभिः नरूणाम् दिव्यानाम् हसदैव ते चन्द्रिचरणौ फलानि स्वस्थेभ्यः किसलयकराग्रेण ददताम् दरिद्रेभ्यो भद्राम् श्रियमनिशमह्नाय ददतौ ददारे दीनेभ्यः श्रियमनिशमाशानुसदृशी अमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारस्तवकसुभगे यातु चरणे विमज्जन्मज्जीवः कर्णचरणषट्चरणता पदन्यासक्रीडा परिचयमिवारब्धु मनसः स्खलन्तस्ते खेलम् अतस्तेषां शिक्षां सुभगमणिमञ्जीररणिदच्छलादा चक्षाणम् चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिवस्वच्छच्छाया खडितकपटप्रच्छदपटः
त्वदीयानां भासां प्रतिफलन रागारुणदया शरीरे शृङ्गारो रसैव दृशां दोग्धिकुतुकम् हराला केशेषु प्रकृति सरला मन्दहसिते शीशाभा चित्रे वृषदुपलशोभा कुचलने वृषं तन्वी मध्ये पृथुरुरसि चारोह विषये जगद्धातु शम्भो जयति कर्णा काचिदरुणा करन्तकस्तूरी रजनिकरबिम्बं जलमयम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् भूयो भूयो निबिडयति नूनं तव कृते पुराराधेरन्तः पुरमसि ततस्त्वच्चरणयोः सकर्म्या मर्यादा तरलकरणानाम सुनः तथा केते कलत्रं वैगात्रं कति कति भजन्ते न कवयः श्रियो देव्या को वाैरपि महादेवं हित्वा तव सति सतीनामचरमे कुचाभ्रामासङ्गः किरामापुर्देवीं रुधिरगृहिणीमागममितो हरेः पत्नीं पद्मां हरसहचरीमद्वितनया तुरीया कापि त्वं दुरधिगमनि सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषि कदा काले मातः कथय कलितालक्तकरसम् विवेयं विद्यार्थी तव चरणनिर्वेचनजलम् प्रकृत्या मूकानाम् अपि च कविता कारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसता सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रते पातिव्रत्यम् शिथिलयति रम्येण वपुषा चिरञ्जीवन्ने वक्षपित पशुपाशव्यतिकरः परानन्दाभिख्यम् रसयति रसं बद्धजनवान् प्रदीपज्वालाभिः दिवसकरणीराजनविधिः सुधासूतेश्चन्द्रोपलजलवैरभिरचना स्वकीयैरम्भोभिः सलिलनिधिसौहृत्यकरणम् त्वदीयाभिर्वाक्तिः तव जननि वाचां स्तुतिरियम् त्वदीयाभिर्वाक्तिः तव जननि वाचां स्तुतिरियम् त्वदीयाभिर्वाक्तिः तव जननि वाचां स्तुतिरियम् చెప్పండి ఏదైతే ఫలం పరమేశ్వర అర్పణమస్తు शिवशक्त्या युक्ता यदि भवति शक्तः प्रभवितुम् रचे देवं देवो न खलु कुशलः स्पन्दितुम्
अतस्त्वामाराध्याम् हरिहर विरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृत पुण्यः प्रभवति तनीयां सम्पांसुं तव चरण पङ्क्तेरुह भवम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकान् विकलम् वहत्येनं शौरिः कथमपि सहस्रेण शिरसा हरः संक्षुभ्यैनम् भजति भसितो धूलनदी अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तवकमकरन्द्रश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुमराहस्य भवति त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयाद्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये रोगानां तव हि चरणावेव निपुणौ हरिस्त्वामाराध्य प्रणतजन सौभाग्यजननी पुराणादी भूत्वा पुररिपुमभिक्षोभमनयत् स्मरूपित्वा नत्वा नतिनयनलेख्येन वपुषा मुनीनामप्यन्तः प्रभवति मोहाय महता धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायोधनरथः तथाप्येकः सर्वम् हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजयते वणत्काञ्चीदामा करिकलभकुम्भस्तनदा परीक्षीणा मध्ये परिणत शरच्चन्द्रवदना धनुर्बाणान् पाशम् शृणिमपि दधाना करतलैः पुरस्तादास्तां नः पुरमथिदुराहो पुरुषिका सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयाम् भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरी महीं मूलाधारे कमपि मणिपूरे हुतवहम् स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथम् सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारा सारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमध्युष्टवलयम् स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणि चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रत्रिवलयत्रिरेखाभिः सार्धम् तव शरणकोणाः परिणताः त्वदीयं सौन्दर्यं तु हि न गिरिकन्ये तुलयितुम् कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौत्सुक्यात्
अमरललनायान्ति मनसा तपोभिर् दुष्प्रापाम् अपि गिरिशसायुज्य पदवी नरं वर्षीयासं नयन विरसं धर्म सुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणी बन्धाः कुचकलश विस्रस्त सिचयाः हठात् प्रत्यं काञ्च्यो विगलित दुपूरा युवतयः क्षितौ षट् पञ्चाशत् द्विसमधिक पञ्चाशत् उदके उदाशे त्वा षष्टिः चतुरधिक पञ्चाशदनिने निवित्रिषट्त्रिंशत् मनसि च चतुष्षष्टिरितिये मलूखास्तेषामभ्युपरिदव पादाम्बुजयुगम् शरज्जोत्स्ना शुद्धा शशीन्द्रचटाचूटमकुटा वरन्द्रा सत्राणस्फटिकघटिका पुस्तककरा सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरिमधुरीणां गणितयः कवीन्द्राणां चेतः कमलवनपालातपरिचिम् भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्चि प्रेयस्याः तरुणतर शृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सदां रञ्जनममी सवित्रीभिर्वाचा शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सह जननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वा देवी वदनकमलामोदमधुरे तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः अरुणिमणिमग्नां स्मरति यः भवन्त्यस्यत्रस्य त्वनहरिणशालीन नयनाः सहो वश्यावश्याः कति कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हरार्थं ध्यायेद्यो हरमहिषिते मन्मथकला ससत्यः संक्षोभम् नयति वनिता इत्यति लघु त्रिलोकीमप्याशुद्धमयति अमीतुस्तनयुगा किरन्ति मङ्गेभ्यः किरणनिकुरुमामृतरसम् कृत्वा मा धत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पम् शमयति शकुन्ताधिव इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया कटिल्लेखा तन्वीं तवनशशिवैश्वानरमयी निषण्णां षण्णामप्युपरि कमलानां तव कला महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तो दधति परमाह्लादलहरी भवानि त्वं दासे मयि वितर दृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निज सायुज्य पदवी मुकुन्द ब्रह्मेन्द्र स्फुटमकुट नीराजित पदा त्वया हृत्वा वामं बहुर परिदृप्तेन मनसा शङ्के हृदमभूत्
yate tatvadrupam sakalamarunabham trinayanam ujabhyamanandram yugasahasrayashashipadalamakutam jagatsute dhata harinavadiruddha shapayate yaraskurvandhetadvamindrayamapivapurishasthirayate sadapurvasarpam